श्रीगुरुभ्यो नमः। इदानीं रप्रत्याहारखण्डनं क्रियते। तत्र रप्रत्याहारः नास्ति इति खण्डनार्थं किं करोति? लन् सूत्रे लकारोत्तर अकारः विद्यते किल, सः अकारः यदि अनुनासिकत्वेन अङ्गीक्रियते तदानीमेव तस्य इत्संज्ञा प्राप्तिः विद्यते। इत्संज्ञायां सिद्धायामेव र इति प्रत्याहारस्य सिद्धिः भवति। एवञ्च प्रथमं तस्य कः धर्मः अपेक्ष्यते? अनुनासिकत्वम्। अनुनासिकत्वं नास्ति इति उक्तवान् नागेशः। परेतु इत्युक्ते लन् इत्यत्र अकारस्य अनुनासिकत्वं नास्ति इति वदति। अनुनासिकत्वं नास्ति इत्युक्ते इत्संज्ञा नास्ति, इत्संज्ञा नास्ति इत्युक्ते र इति प्रत्याहारः एव नास्ति इति तात्पर्यं। मूलतः छिनत्ति, सः मूलं छिनत्ति। अस्य अनुनासिकत्वे इत्युक्ते यदि अस्य अनुनासिकत्वे इत्संज्ञकत्वे र इति प्रत्याहारे सिद्धे सति अतोल्रान्तस्य इति सूत्रे पाणिनिः लकारं नोच्चारयेत्। कथम् उच्चार्येत्? अतोरान्तस्य इत्येव उच्चार्येत्। एवञ्च एवं वक्तव्यं, वस्तुतः र इति प्रत्याहारे इष्टे सति अतोल्रान्तस्य इति पाणिनिः लकारं नोच्चारयेत्। तथा एव वदेत्। परन्तु कुत्र वदति? 2 स्टेप् मुन्नाडि पोई सोल्றார்। पंक्ति किं प्रणयनं पश्य। परेतु अस्य अनुनासिकत्वे अतोल्रेति सूत्रे पाणिनिः लकारं नोच्चारयेत्। अतोल्रान्तस्य इति सूत्रे लकार उच्चारणस्य अस्य अनुनासिकत्वस्य च कः सम्बन्धः? एवञ्च अस्य अनुनासिकत्वे इत्संज्ञायां सत्यामेव रप्रत्याहारः सिद्ध्यति। मूलमेव अहं तावत् त्यजामि इति वदति। प्रत्याहारेणैव निर्वाहात् इत्युक्ते एवं पश्यतु, माहेश्वरसूत्रेषु यदि कस्यचित् अनुनासिकसंज्ञा तत्र कारणं विना न किमपि अत्र अङ्गीक्रियते। माहेश्वरसूत्रे अज्वर्णानां यदि अनुनासिकत्वम् इष्यते तर्हि तस्य फलं किं भवितुमर्हति? प्रत्याहारः एव फलम्। एवञ्च यदि प्रत्याहाररूपं फलं नास्ति तर्हि अनुनासिकत्वं नाङ्गीकर्तव्यम् इत्यर्थः। एवञ्च र इति प्रत्याहारः नास्ति इति यदि अङ्गीकुर्मः तर्हि अत्र तावत् अनुनासिकत्वमेव मास्तु। यदि अस्य अनुनासिकत्वं तर्हि रप्रत्याहारसिद्धिः। यदि रप्रत्याहारसिद्धिः तर्हि अतोल्रान्तस्य इति लकार उच्चारणे अवगतं वा? एवं बहु मध्ये अवधानम् अस्ति सर्वत्र। तथापि यः ज्ञाता विद्यते सः जानाति इति कृत्वा एवं विन्यासः, शब्दविन्यासः, वाक्यविन्यासः। किञ्च अस्य इत्संज्ञकत्वे बहुषु यन्पदघटितसूत्रेषु अर्धमात्रा लाघवानुरोधेन यप्रत्याहारेणैव व्यवहरेत्। अवगतम्? यन् इति मास्तु इति यदि लन् इत्यत्र अकारस्य अनुनासिकत्वम् अङ्गीक्रियते तर्हि न केवलं र इति प्रत्याहारः, या इति प्रत्याहारः अपि कर्तुं शक्यः एव। तर्हि कः भेदः? तत्र पर्यायाणां मध्ये लाघवगौरवचर्चा नास्ति इति एका परिभाषा। तत्र पर्यायपदानां विषये अयमेव शब्दः उपयोक्तव्यः इति लाघवगौरवचर्चा न आदरणीया इति विद्यते। तथापि मात्राभेदः विद्यते किल। या इत्युक्ते अर्धमात्रा लाघ, यन् इत्युक्ते अर्धमात्रायाः आधिक्यं भवति। वस्तुतः लन् इत्यत्र अकारस्य अनुनासिकत्वे या इत्येव उच्चर्यते, परन्तु नोच्चरितवान्। वस्तुतः अर्धमात्रा लाघवेन पुत्रोत्सवं मन्यन्ते वैयाकरणाः इति परिभाषा आचार्यपाणिनेः इष्टा। तद्रीत्या यदि वदामः तर्हि यन् इत्येव सः वदेत्,
परन्तु यण् इति न उक्तवान् या इत्येव वदेत् यण् इति न वदेत् परन्तु यण् इत्येव उक्तवान् या इति न उक्तवान् तर्हि या इति प्रत्याहारः तस्य न इष्टः यदि प्रत्याहारः न इष्टः तर्हि लण् इत्यत्र अकारस्य अनुनासिकत्वं तस्य नेष्टमिति ज्ञायते इति वदति यण्पदघटितसूत्रेषु यण्पदघटितानि सूत्राणि बहूनि सन्ति कुत्रापि या इति नोच्चरितवान् सर्वत्र यण् इत्येव उच्चरितवान् इनो यण् सर्वम् अनुनासिकस्य यरोनुनासिक इति उच्यते इको यणचि इति किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे आचा इति तृतीयहेतोः अव्यापकत्व आपत्तिः तत्तावत् बहु दूरम् आगतः अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे इति वदति अच् इति प्रत्याहारः अच् इति प्रत्याहारे अनुबन्धानां ग्रहणं नास्ति इति वदति ग्रहणाभावे ग्रहणाभावः ग्रहणाभावे ग्रहणाभावरूप कार्यं प्रति हेतुत्रयं वदति अच् प्रत्याहारे अनुबन्धानां ग्रहणाभावः इति विषये सप्तमी विद्यते किल इति विषये हेतुत्रयम् उच्यते तेषु त्रिषु हेतुषु तृतीयहेतुः तावत् अव्यापकः भवति कदा इत्युक्ते लण् इत्यत्र लकारोत्तर अकारस्य अनुनासिकत्वे लण् इत्यत्र लकारोत्तर अकारस्य अनुनासिकत्वम् इति तव पक्षः तस्य अनुनासिकत्वं तदनन्तरम् अतः इत्संज्ञा तदनन्तरं तस्य रा इत्यनेन सह प्रत्याहारः इति एतत् सर्वं यदि इष्टं तर्हि अच् प्रत्याहारे अनुबन्धानां ग्रहणाभावः इति विषयः अस्ति किल तस्मिन् विषये ग्रहणाभावसाधक हेतवः त्रयः उक्ताः तेषु त्रिषु हेतुषु तृतीयहेतुः अव्यापकः स्यात् इत्येवं पङ्क्त्यर्थः अनुबन्धानाम् अच् प्रत्याहारे अनुबन्धानाम् इति वदतु अच् इति प्रत्याहारे अत्र तावत् अच् इति प्रत्याहारे अनुबन्धानां ग्रहणाभावविषये अनुबन्धानां ग्रहणाभावविषयकहेतुत्रयं यदुक्तं तेषु त्रिषु हेतुषु तृतीयहेतुः अव्यापकः भवति हेतोः अव्यापकत्वं तावत् दोषाय हेतुः कथं स्यात् व्यापकः स्यात् व्यापकः इत्युक्ते किं हेतुत्वेन यत् स्वीक्रियते तत् तावत् अवश्यं हेतोः अव्यापकत्वं स्यात् इति वदति विषयः वदतः वा पूर्वमेव उक्तं पुनः अहं वदामि परन्तु अत्र पश्यतु तत्र प्रत्याहारे अनुबन्धानां ग्रहणं कुतः न इति सामान्यप्रश्नः नास्ति सः प्रश्नः अपि तु विशेषविषयकः प्रश्नः इत्युक्ते अच् प्रत्याहारे अनुबन्धानां ग्रहणं किमर्थं नास्ति इत्येव प्रश्नः त्वया किं चिन्त्यते सः प्रश्नः सामान्यप्रश्नः सामान्यविषयकः प्रश्नः इत्युक्ते प्रत्याहारसामान्यविषयकः प्रश्नः सर्वेषु अपि प्रत्याहारेषु मध्ये विद्यमानानाम् अनुबन्धानां किमर्थं ग्रहणं नास्ति इति सः प्रश्नः क्रियते इति त्वया विचिन्त्यते परन्तु तत् न तर्हि सः प्रश्नः अज्विषये एव क्रियते अत एव वदति किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे एवञ्च पूर्वपक्षे किं चिन्तयति सः प्रश्नः प्रत्याहारसामान्यविषयकः
परन्तु अयं किं वदति सः प्रत्याहारविशेषविषयकः इत्युक्ते अच् प्रत्याहारविषयकः सः इति निश्चित्य एवञ्च अच् प्रत्याहारविषये अनुबन्धानाम् अग्रहणे यः तृतीयहेतुः निर्दिष्टः सः तृतीयहेतुः नोपपद्यते तस्य व्यापकत्वं न भवति अवगतं वा एवञ्च भाष्यपङ्क्तिः भाष्यविचारः केवलम् अज्विषयकः इति निश्चित्य अयम् उपरि गच्छति तर्हि अनेन किं साधनीयम् इत्युक्ते भाष्यप्रश्नः अच्विषयकः एव न हल्विषयकः न प्रत्याहार सामान्यविषयकः इति तदपि साधनीयं तस्मिन् पक्षे तृतीयहेतुः अव्यापकः इति तदपि साधनीयम् किञ्च अनुबन्धानाम् अच् प्रत्याहारे ग्रहणाभावे आचाराद् अप्रधानत्वात् लोपश्च बलवत्तरः इति भाष्योक्तस्य तृतीयहेतोः अव्यापकत्वम् आपत्तिः इत्युक्ते हेतुः कथं स्यात् इत्युक्ते व्याप्यः स्यात् किल वह्निः व्याप्य धूमवान् इति वदामः तर्हि वह्निः व्यापकः धूमः व्याप्यः तर्हि यः व्याप्यः विद्यते स एव हेतुः भवति प्रकृते किं तस्य तावत् अव्यापकत्वं भवति तृतीयहेतोः अव्यापकत्वं भवति इत्युक्ते लोपश्च बलवत्तरः प्रत्याहारे अनुबन्धानाम् अग्रहणे लोपः बलवत्तरः इत्युक्ते लोपः अवश्यं भवति इत्युक्तं किल तत्र लोपः न भवति लोपः भवति अवश्यं भवति इति त्वया उक्तं परन्तु लोपः न भवति अत्र अहं चिन्तये तत्र यथा वा अनुमानस्थले हेतुः साध्यम् इति तादृशसम्बन्धः तादृशहेतु साध्ययोः यः सम्बन्धः सः मास्तु सामान्यतया हेतुः तावत् अव्यापकः इत्युक्ते अत्र अनुमानस्थने यः हेतुः सः हेतुः मास्तु अवश्यं लोपः भवति एवञ्च प्रत्याहारे विद्यमानानाम् अनुबन्धानाम् अग्रहणे आचारः एकः हेतुः कारणम् इति स्वीकुर्मः यदि आचाररूपकारणं नाद्रियते तर्हि अप्रधानत्वम् इति एतत् तृतीयं कारणं स्वीक्रियताम् अप्रधानत्वमपि नास्ति इति यदि मन्यते तर्हि लोपः अवश्यं भवति इति स्वीक्रियताम् सः लोपः न भवति कदा त्वया लण् इत्यत्र अकारस्य लण् इत्यत्र अकारः अनुनासिकः इति उच्यते किल तस्मिन् पक्षे तस्य किं न भवति लोपः एव न भवति पश्यतु एकैनैव विचारेण नागेशः किं करोति अयं प्रश्नः प्रत्याहारेणुबन्धानाम् इति अयं प्रश्नः केवलम् अच् प्रत्याहारविषयकः एव इति तदपि निरूपयति लन् सूत्रे हयवर्ट् इत्यादिषु हकारादिषु अकारः उच्चारणार्थकः इति यथा वा हकारोत्तर अकारः यकारोत्तर अकारः इति ते सर्वेपि अकाराः उच्चारणार्थकाः स्वीक्रियन्ते न तु अन्यार्थकाः विशिष्य न ते प्रत्याहारार्थकाः इति अङ्गीक्रियन्ते तद्वदेव लण् इत्यत्र विद्यमानः अपि अकारः उच्चारणार्थकः स्वीकर्तव्यः अन्यार्थकत्वेन न स्वीकर्तव्यः विशिष्य प्रत्याहारार्थकत्वेन न स्वीकर्तव्यः यदि तथा त्वया स्वीक्रियते
तर्हि किं भवति तस्य लोपप्रसक्तिरेव न भवति कदा कस्मिंश्चित् सन्दर्भे कस्मिन् सन्दर्भे इति पृष्टे अयं वदति त्वया तत्र हलन्त्यं सूत्रविषये अन्योन्याश्रय दोषपरिहाराय या प्रक्रिया आदृता यः क्रमः आदृतः तस्मिन् क्रमे त्वया आदृते तस्मिन् क्रमे यदि पश्यामः तर्हि तस्मिन् पक्षे क्रमे इत्युक्ते तस्मिन् पक्षे यः क्रमः तादृशक्रमविशिष्टे तस्मिन् पक्षे लकारोत्तर अकारस्य लोपः एव न प्राप्नोति भाष्यकारः किमुक्तवान् चिन्ता मास्तु प्रत्याहारे अनुबन्धानां ग्रहणं नास्ति आचारः एकः हेतुः अनुमानस्थने यः हेतुः तत् नाङ्गीक्रियतां तर्हि श्रमः हेतुः नाम कारणम् आचारात् तस्य अग्रहणम् अप्रधानत्वात् तस्य अग्रहणं लोपस्य बलवत्वात् तस्य अग्रहणं लोपस्य बलवत्वात् इति उक्तं किल इदानीं तव पक्षे पश्यतु यथा वा अयि उन् इत्यत्र नकारः अनुबन्धः ऋळक् इत्यत्र ककारः अनुबन्धः एवोङ् इत्यत्र ङकारः अनुबन्धः अयौच् इत्यत्र चकारः अनुबन्धः हयवरट् इत्यत्र टकारः अनुबन्धः तद्वत् लन् इत्यत्र अकारोपि अनुबन्धः नकारोपि अनुबन्धः तव पक्षे हयवरट् इत्यादिषु हकारोत्तर अकाराः न अनुबन्धाः उच्चारणार्थकाः इत्युक्ते ते किमर्थम् अत्र घटिताः इति प्रश्ने उच्चारणपर्यन्तं ते भवेयुः उच्चारणरूप अर्थे फले प्रयोजने जाते सति ते स्वयमेव स्वगृहं गच्छन्ति इति अर्थः अवगतं वा परन्तु लन् इत्यत्र अकारः तव पक्षे उच्चारणार्थकः नास्ति सः अनुनासिकः यदि अनुनासिकः तर्हि तस्य इत्संज्ञा भवति तर्हि प्रत्याहारः भवति इति उक्तं किल तर्हि अत्र पश्यतु हलन्त्यं सूत्रे अन्योन्याश्रये दोषपरिहाराय कश्चन क्रमः उक्तः किल तादृशक्रमविशिष्टपक्षे पश्यतु त्वया किम् उक्तं प्रथमं तावत् हलन्त्यम् इत्यत्र हल् इति सूत्रे अन्त्यः लकारः इत्संज्ञकः तर्हि तस्मिन् स्तरे तावत् केवलं लकारः इत्संज्ञकः तदनन्तरं किम् उक्तं त्वया हलन्त्यमिति प्रत्याहारः प्रथमं कर्तव्यः तर्हि तव पक्षे प्रथमः प्रत्याहारः कः इति पृष्टे हल् एव तर्हि हल् इति प्रत्याहारः इदानीं पश्यतु इदानीं सः प्रश्नः उदेति वा न वा उदेति कः द्वितीय हल् इति प्रत्याहारः सिद्धः प्रत्याहारे हल् प्रत्याहारे अनुबन्धानां कथं ग्रहणं नास्ति तर्हि सः किं वदेत् प्रत्याहारेणुबन्धानां कथम् अज्ग्रहणेषु न इति विद्यते यद्यपि भाष्ये अज्ग्रहणेषु इति अच्पदं विद्यते तथापि अच्पदं तावत् उपलक्षणम् इति स्वीकृत्य अच् इति इदं पदं तावत् प्रत्याहारसामान्य उपलक्षकम् इत्युक्ते प्रत्याहारेणुबन्धानां कथम् अजादिग्रहणेषु इति तव पक्षः तस्मिन् तं पक्षमहं साधयामि एवञ्च तादृशपक्षम् आश्रित्य कः प्रश्नः प्रकृते इत्युक्ते हल् प्रत्याहारे अनुबन्धानां कथं ग्रहणं नास्ति इति प्रश्नः उत्तरं किं भाष्यकारसूत्रम् आचारात् इत्युक्ते टकार हयवरट् इत्य हकारोत्तर अकार यकारोत्तर अकारादिविषये प्रश्नः नास्ति टकारादारभ्य एव प्रश्नः हयवरट् टकारः हयवरट् लन् इत्यत्र नकारः इति लन् इत्यत्र यथा वा नकारविषये प्रश्नः तद्वत् लकारोत्तर अकारविषये अपि प्रश्नः तव पक्षे किमर्थं एतेषां ग्रहणं नास्ति हल् इत्युक्ते यथा वा इतरव्यञ्जनवर्णाः गृह्यन्ते तथा हयवरट् इत्यत्र टकारः लन् इत्यत्र अकारोपि ग्राह्यः एव किल इति प्रश्नः आचारः नास्ति इति एकम् उत्तरं सः प्रधानः नास्ति केवलं लकारोत्तर अकारविषये एव प्रश्नं पश्यामः आपत्तिं पश्यामः किमर्थं हल् इत्यत्र अकारस्य ग्रहणं नास्ति आचारः द्वितीयः हेतुः तावत् अप्रधानः तृतीयः हेतुः लोपः बलवत्तरः इति
परन्तु अस्मिन् पक्षे लोपः एव न प्राप्नोति किल किं कारणम् इदानीं सः अनुनासिकः स्वीक्रियतां तव पक्षे यदि अनुनासिकः तर्हि तस्य इत्संज्ञा इत्संज्ञा केन भवति इत्युक्ते उपदेशे अनुनासिक इति सूत्रेण वित्संज्ञा परन्तु तत्सूत्रम् इदानीं तावत् न प्रवृत्तं किं कारणम् इत्युक्ते इदानीं हल् इत्यनेन हल् प्रत्याहारसिद्धिः प्रत्याहारबोध्यवर्णानां सिद्धिः तदनन्तरमेव हल् इत्युक्ते व्यञ्जनवर्णाः इति निश्चयः भवति तदनन्तरमेव किं कर्तव्यं पुनः अपि हलन्त्यम् इति सूत्रं वक्तव्यं तदनन्तरमेव किं भवति सर्वेषां तावत् अयुन् इत्यादिषु विद्यमाननकारादीनां इत्संज्ञा भवति तदनन्तरं पुनः आदिरन्तेन संहिता इति सूत्रेण अच् इति प्रत्याहारः साधनीयः तदनन्तरं तावत् उपदेशे अनुनासिक इति सूत्रं तेन किं भवति तदानीमेव लन् इत्यत्र अकारस्य तावत् इत्संज्ञा प्राप्तिः सुदूरं गन्तव्यं तर्हि प्रथमस्तरे तावत् हल् इत्युक्ते अस्मिन् स्तरे तव पक्षे लकारोत्तर अकारस्य अनुनासिकत्वेन अङ्गीकारे सत्यपि तस्य इदानीम् इत्संज्ञा नास्ति इति कृत्वा लोपः न प्राप्नोति तर्हि लोपश्च बलवत्तरः इति हेतुः न प्राप्नोति तर्हि किं भवति हल् इत्युक्ते अस्मिन् स्तरे अनुनासिकाकारस्य ग्रहणं भवति अवगतं वा अनुनासिकस्य अकारस्य ग्रहणे सति अस्मिन् स्तरे एतद् इदानीं कालान्तरे गृहीतस्य अकारस्य तावत् निवर्तनं भवतु प्रथमस्तरे गृहीतस्य हल् इत्युक्ते हल् प्रत्याहारवाच्यत्वेन ये ह य व ऋ ल अ ङ म इति एतेषु अकारस्य ग्रहणं मास्तु इति किमपि वाक्यं नास्ति एवञ्च हल् इत्युक्ते अकारस्य अवश्यं ग्रहणं भवति सदा तर्हि किं भवति आ इति अनुनासिकस्य हल्त्वं स्यात् आ इति ह्रस्व अनुनासिकस्य एव हल्त्वम् इतरेषाम् अकारादीनां हल्त्वं नास्ति इति वक्तुं न शक्नुमः किं कारणं जातिपक्षः आद्रियते इति उक्तं तर्हि आ इति यद्यपि ह्रस्वत्वविशिष्टः अनुनासिकत्वविशिष्टः तथापि तत्र गुणान् त्यक्त्वा जातिपक्षम् आश्रित्य अत्वजातिविशिष्टव्यक्तयः ग्राह्याः तर्हि दीर्घादयः अपि ग्राह्याः तर्हि ह्रस्व अष्टादशानाम् अपि अकाराणां हल्त्वं स्यात् तर्हि मामागस्त्रायस्व इत्यत्र मा इत्यत्र मामागस्त्रायस्व इति विद्यते किल तत्र अनुस्वारः ननु मा इति आकारः अनुनासिकः अवगतं वा तस्य किं वस्तुतः सः ननु सः इदानीम् अनुनासिकः विद्यते एवञ्च अनुनासिकात् परः सः नास्ति इदानीं तावत् सः आकारः हल् इति ग्रहीतुं शक्यः एवञ्च मोनुस्वारः इति सूत्रेण माम् इत्यत्र मकारस्य अनुप्राप्तिः भवति एवं बहु सर्वत्र सोष्टि इत्यत्रापि उक्तम् अन्यत्रापि यत्र कुत्रापि यत्र अकाराः सन्ति तत्र सर्वत्र अकारः हल्त्वेन आश्रित्य पूर्वत्र विद्यमानवर्णानां हल्त्वनिमित्तककार्याणि भवेयुः तदेव तत्र सशम्भुः इत्यत्र एतद्दोः श्लोको इति प्रकृतसूत्रेणेव तत्र अलोपः तत्र इदं सुलोपः कर्तव्यः यदि तत्र अकारस्यापि हल्त्वं स्यात् तर्हि हल्न्याभ्यो दीर्घासूत्रस्य कृतं हल्सूत्रेणेव अत्र कर्तुं शक्यते तस्मात् एतत्तोः सूत्रस्य वैयत्यं स्यात् सत्यं तदेव एवं बहु वक्तुं शक्यते तर्हि किं कर्तव्यम् इति सः पृच्छति तदानीं नागेशपक्षे उत्तरम् एवं भवति पश्यतु अन्योन्याश्रयदोषपरिहाराय या प्रक्रिया आद्रियते सा प्रक्रिया असाध्वी इति अहं न वदामि सा प्रक्रिया तथैव अस्तु मम पक्षे पश्यतु रा इति प्रत्याहारः आचार्यस्य न इष्टः तर्हि
लन् इत्यत्र लकारोत्तर अकारः अनुनासिकः नास्ति एवञ्च तस्य लोप एवञ्च तस्य स्वतः निवृत्तिः भवति हकारादिषु अकारः उच्चारणार्थः इत्युक्तं किल यथा वा हकारोत्तर अकारस्य उच्चारणार्थे निष्पन्ने स्वतः निवृत्तिः तद्वत् लन् इत्यत्रापि लकारोत्तर अकारस्य उच्चारणरूपफले जाते स्वतः निवृत्तिः एवञ्च प्रत्याहारे अनुबन्धानां कथम् अग्रहणेषु न इत्युक्तं किल अत्र अयं प्रश्नः कुत्र भवति इति पृष्टे अयं प्रश्नः किं विषयकः इति पृष्टे हयवरट् इत्यत्र टकारविषयकः लन् इत्यत्र नकारविषयकः लन् ञमङ्गणनम् इत्यत्र मकारविषयकः एवं तावत् अन्ते तत्तत् सूत्रेषु अन्ते श्रूयमानानां हल् व्यञ्जनरूपाणाम् अनुबन्धानां विषये एव कथं ग्रहणं नास्ति इति प्रश्नः अयं प्रश्नः तत्र उचितः एव किमर्थम् इति पश्यतु इदानीं यण् इति वदति यण् इति प्रत्याहारे मध्ये टकारः अस्ति यवरट् लन् इदानीं तावत् यद्यपि हल् इत्यत्र सर्वे व्यञ्जनवर्णाः एव तथापि मध्ये निविष्टानाम् अनुबन्धानां ग्रहणं नास्ति इति पक्षः इष्टः एव अतः एवञ्च उदाहरणं कुत्र यण् इति प्रत्याहारे मध्ये निविष्टस्य टकारस्य किमर्थं ग्रहणं न इति पृष्टे आचारः अप्रधानः लोपः बलवत्तरः लोपः प्राप्नोति किमर्थम् इदानीं तावत् अस्मिन् पक्षे लोपः न प्राप्नोति परन्तु कालान्तरे किं कालान्तरे इत्युक्ते इदानीं तावत् इदानीं प्रथमस्तरे तावत् हल् इत्युक्ते इदानीमेव प्रथमं हल् प्रत्याहारः क्रियते तर्हि हल् प्रत्याहारबोध्यत्वं केषां भवति इत्युक्ते सर्वेषां भवति इदानीं क्लेशः नास्ति किम् इत्युक्ते इदानीं कः प्रत्याहारः क्रियते केवलं हल् प्रत्याहारः क्रियते यन् प्रत्याहारः इदानीं न क्रियते किं कारणम् इत्युक्ते यन् प्रत्याहारः कर्तुं न शक्यः किं कारणम् इत्युक्ते लन् इत्यत्र नकारस्य इत्संज्ञा अस्मिन् स्तरे न जाता अस्मिन् स्तरे कस्य इत्संज्ञा हल् इत्यत्र लकारस्य एव एवञ्च एकः एव प्रत्याहारः कर्तुं लकारावधिकः हल् इत्यत्र विद्यमान लकारम् अवधित्वेन आश्रित्य एक एव प्रत्याहारः कर्तुं शक्यः स च प्रत्याहारः अस्माकं सौकर्यानुरोधेन हल् इति सः क्रियते अवगतं वा हल् इति सः क्रियते क्रियते इल्लडा इदु वेर मारि कूड सोल्लணும் इदानीम् एवं वदामि अहम् इन्नु कोञ्चं माति सोल्लணும் भवतु इदानीम् एवञ्च अस्मिन् स्तरे हयवरट् इत्यत्र टकारस्य ग्रहणे क्लेशः नास्ति ग्रहणेपि क्लेशः न किं ख फ चट तौ चट इत्यत्र सः विद्यते हयवरट् इत्यत्र यः टकारः स एव चटतौ इत्यत्रापि विद्यते लन् इत्यत्र यः नकारः स एव ञमङ्गणनम् इत्यत्र विद्यते एवञ्च तस्य केवलं द्विवारं ग्रहणं तेन क्लेशः नास्ति एवञ्च सर्वस्यापि हल्त्वं विद्यते अस्मिन् स्तरे तदनन्तरं किं वयं कुर्मः तत्र हलन्त्यमिति सूत्रेण सर्वेषां तावत् अन्ते विद्यमानानाम् अयि उण् नकारस्य ऋलक् ककारस्य एवं नकारस्य इति सर्वेषाम् इत्संज्ञां कुर्मः सर्वेषाम् इत्संज्ञाकरण अनन्तरं तावत् अच् प्रत्याहारसिद्धिः तदनन्तरं कालान्तरे यदि तत्र तावत् कः प्रश्नः कालान्तरे इको एणचि इति सूत्रं क्रियते कालान्तरे तदानीं तावत् यन् इत्यत्र प्रप्रथमं हल् इत्युक्ते टकारस्य हल्त्वेन ग्रहणं कृतं दोषः अपि नास्ति गुणः अपि नास्ति लाभोपि नास्ति किमपि हानिः अपि नास्ति परन्तु इको एणचि इत्यत्र यन् इत्युक्ते कथं ग्रहणं न इति प्रश्नः भवति अस्मिन् सन्दर्भे तस्य इत्संज्ञा जाता एवञ्च प्रत्याहारे यन् प्रत्याहारे टकारस्य किमर्थं ग्रहणं न इति पृष्टे आचारात् अप्रधानत्वात् लोपश्च बलवत्रः लोपः प्राप्नोति तव पक्षे तावत् प्रप्रथमम् अयं विलक्षणः वर्णः कः अकारः सर्वेपि व्यञ्जनवर्णाः अकारः तावत् अज्वर्णः एवञ्च तस्मिन् सन्दर्भे तस्य किं नास्ति इति पृष्टे तस्य किम् अनुबन्धत्वम् अनुनासिकत्वं नास्ति अनुबन्धत्वं नास्ति लोपप्राप्तिरपि नास्ति एवञ्च
तस्मिन् पक्षे तस्मिन् स्तरे हल् इत्युक्ते अकारस्यापि ग्रहणं स्यात् तर्हि तस्मिन् स्तरे अकारस्य हल्त्वं सिद्धं किल तादृश अकारनिष्ठ हल्त्वम् आश्रित्य एतत् सर्वम् अनिष्टं प्राप्नोति सोऽस्ति इत्यवम् तस्य निवृत्त्यर्थम् उपायः नास्ति व्यञ्जनवर्णानां विषये तावत् तस्मिन् स्तरे ग्रहणं भवतु कालान्तरे निवृत्तिः भवति क्लेशः नास्ति इको एनचि इत्यत्र चत्वारः एव वर्णाः एवञ्च उद्देश्ये चत्वारः विधेयेपि चत्वारः इति तत्सर्वं यथासङ्ख्यमनुदेशसमानः इति पक्षः सङ्गच्छते टकारग्रहणे सति यथासङ्ख्यमनुदेशसमानं न भवति समत्वं नास्ति इति कारणात् उद्देश्यविधेययोः समत्वं नास्ति सङ्ख्याकृतसमत्वं नास्ति इति कृत्वा एवञ्च क्लेशः अस्ति अवगतं वा किञ्च अहं वदामि अयं प्रश्नः हल् विषयकः एव नास्ति पश्यतु यदि हल् विषये तर्हि किं भवति त्वया किम् उक्तं भाष्ये स्पष्टं विद्यते प्रत्याहारेऽनुबन्धानां कथम् अज्ग्रहणेषु न इति अच् स्पष्टं विद्यते तत्र तव पक्षे यद्यपि अच् इत्युक्तं तथापि तत् उपलक्षणम् इतरप्रत्याहाराणाम् उपलक्षणम् इति व्याख्यानं कर्तव्यम् अहं किं वदामि केवलं सः प्रश्नः अज्विषये एव कृतः इति हल् विषये हल् इति प्रत्याहारे मध्ये विद्यमानानाम् अनुबन्धानां प्रथमस्तरे ग्रहणे कृतेपि कालान्तरे तेषां निवृत्तिः भवति प्रथमस्तरः इत्युक्ते प्रथमस्तरे तावत् केवलं हल् इत्येकः एव प्रत्याहारः एवञ्च तादृश एकप्रत्याहारबोधितवर्णानां मध्ये व्यञ्जनानाम् अपि अस्तित्वं विद्यते इति प्रश्ने चिन्ता मास्तु क्लेशः मास्तु इति उत्तरं कालान्तरे तेषां निवृत्तिः परन्तु अच् प्रत्याहारविषये त्वया अच् इति प्रत्याहारः कदा क्रियते हल् इति संज्ञा सिद्धा हल् इति प्रत्याहारः सिद्धः हल् इत्युक्ते एते वर्णाः इति जातं तदनन्तरं त्वया किं क्रियते आदिनन्तेन सहि ननु हलन्त्यम् इति सूत्रेण नकारककारादीनाम् इत्संज्ञा क्रियते अयौच् इत्यत्र चकारस्यापि इत्संज्ञा क्रियते भवतु तदनन्तरं किं क्रियते अच् इति प्रत्याहारः साध्यते कुत्र उपदेशे अजुर्णासिकेति सूत्रे अच् इति पदं प्रयुक्तं पश्यतु वयं किम् एवं पठामः पूर्वदिने एव मया उक्तं तत् प्रत्याहारकरणार्थम् एका सामान्या प्रक्रिया विद्यते तां सामान्यां प्रक्रियाम् आश्रित्य प्रथमं तावत् वयं बहु प्रत्याहारान् कुर्मः इति तथा नास्ति उपयुक्तानां प्रत्याहाराणां कः अर्थः इत्येवमेव अस्माकं कार्यं हलन्त्यम् इत्यत्र हल् इति एतत् प्रयुक्तम् एतत् किं प्रत्याहारः कथं कर्तव्यम् एवं कर्तव्यं सिद्धं तदनन्तरं किं सूत्रं विद्यते अच् इत्येव विद्यते तदनन्तरम् अण् इति नास्ति एवञ्च हल् इति प्रत्याहारद्वयं प्रथमस्य हल् इति प्रत्याहारस्य सर्वेपि किं प्रथमस्य हलन्त्यम् इत्यत्र हल् इत्युक्ते हल् इति सूत्रं तथा न वक्तव्यं भवतु हल् इति प्रत्याहारः इत्येव स्वीक्रियतां हल् इति प्रत्याहारस्य तावत् सर्वे व्यञ्जनवर्णाः अर्थाः तदनन्तरं सर्वेषामपि अयुन् ऋलक् इत्येतेषाम् इत्संज्ञा भवति तदनन्तरम् अच् इति विद्यते किल अच् इति प्रत्याहारः कथं कर्तव्यः इति पृष्टे अयुन् इत्यत्र अकारः अयौच् इत्यत्र चकारः एतयोः किं मेलनेन अच् इति प्रत्याहारः सिद्धः कुत्र उपयुज्यते अयं प्रत्याहारः उपदेशे जन्मसु तस्मिन् सूत्रे संशयः तस्मिन् सूत्रे इदानीं पश्यतु हलन्त्यम् इत्यत्र हल् इत्युक्ते हयवरट् इति टकारस्य ग्रहणे लन् इत्यत्र नकारस्य ग्रहणे च अस्मिन् स्तरे क्लेशः नास्ति हयवरट् इत्यत्र यः टकारः विद्यते स एव तावत् खाफा चाटात्ता चट्टतौ इत्यत्र श्रूयते क्लेशः नास्ति परन्तु उपदेशे जमुनासिकेति इति सूत्रे अच् इत्युक्ते तत्र संशयः कः संशयः नकारस्य ग्रहणं भवति तकारस्य ग्रहणं भवति नकारस्य ग्रहणं भवति एवञ्च तदानीमेव अज्ग्रहणेषु प्रत्याहारे अनुबन्धानां कथं ग्रहणं नास्ति इति प्रश्नः आचारः
अप्रधानः लोपः इत्युक्ते अस्मिन् स्तरे लोपः भवति लोपः प्राप्नोति किं कारणम् इत्युक्ते त्वया अच् इति प्रत्याहारकरणात् प्राक् अच् इति प्रत्याहारकरणात् प्राक् अयुन् इत्यत्र नकारस्य इत्संज्ञा कृता त्वया अवगतं वा ऋलुकि ककारस्य अपि इत्संज्ञा कृता नकारस्य अपि इत्संज्ञा कृत्वा चकारस्य अपि इत्संज्ञा कृता सर्वेषाम् इत्संज्ञाकरण अनन्तरमेव अच् प्रत्याहारार्थं क्रमः आगतः तर्हि लोपः प्राप्तः लोपः बलवत्तरः इति कथयति तत् साधु तव पक्षे तावत् यदि अयं प्रश्नः हल् विषये तर्हि फलं नास्ति किल प्रत्याहारे अनुबन्धानां किमर्थं ग्रहणं नास्ति इति अस्तु भोः कुत्र हलन्त्यमिति सूत्रपठनपाठनवेलायाम् इदानीम् इको एनचि इति सूत्रपर्यन्तं नागतं हलन्त्यमिति सूत्रस्य पठनवेलायाम् उपदेशे जनुनासिक इति सूत्रस्य पठनवेलायां च तदुभयं यद्यपि अयं प्रश्नः प्रथममेव कृतः कुत्र अयुन् इति प्रत्याहाराह्निके एव अयं प्रश्नः कृतः परन्तु अस्य प्रश्नस्य प्रथमं प्रवृत्तिः कुत्र इति पृष्टे हलन्त्यमिति सूत्रे तद्वत् उपदेशे जन सूत्रे एव तस्य प्रवृत्तिः एवञ्च उपदेशे जनुनासिक इति सूत्रे विद्यमान अज् विषये अयं प्रश्नः उचितः भवति तदेव प्रश्नस्यापि आवश्यकता नास्ति उत्तरमपि असङ्गतं भवति तृतीयहेतोः अव्यापकत्वापत्तिः तव लोपस्य बलवत्वेपि सः वदति ममापि लोपः बलवान् इति वदति सर्वस्यापि लोपः बलवान् एव इत्संज्ञकानां वर्णानां यः लोपः सः बलवान् तथापि अल्प्रत्याहारसिद्धेः प्राक् कुत्र हल्प्रत्याहारसिद्धिः कदा भवति इत्युक्ते प्रथमं हलन्त्यमिति सूत्रेण लकारस्य इत्संज्ञा तदनन्तरं किं भवति हल् प्रत्याहारः कर्तव्यः हल् प्रत्याहारः यदि इदानीम् अस्माभिः क्रियते आदिनन्तेन सहिता इत्यनेन हकारस्य लकारस्य च मेलनेन हल् प्रत्याहारः क्रियते तस्मिन् सन्दर्भे हल् प्रत्याहारसिद्धेः प्राक् अच् प्रत्याहारनिष्पत्त्यभावेन एवञ्च तव क्रमः कः हल् प्रत्याहारः साधनीयः तदनन्तरं पुनः हलन्त्यमिति सूत्रं तावत् आवृत्तस्य सूत्रस्य अर्थः वर्णनीयः तेन अयुन् इत्यादिषु नकारादीनाम् इत्संज्ञा कर्तव्या तदनन्तरमेव आदिनन्तेन सहिता इति सूत्रं पुनः सञ्चारणीयं तदनन्तरमेव अच् प्रत्याहारः सिद्धिः भवति एवञ्च प्रथमं हल् प्रत्याहारसिद्ध्यनन्तरमेव अच् प्रत्याहारसिद्धिः इति उपदेशे अच् इत्यस्य वाक्यार्थ अभावेन उपदेशे इत्यस्य वाक्यार्थ अभावेन कदा हल् प्रत्याहारसिद्धेः प्राक् हल् प्रत्याहारसिद्धेः प्राक् उपदेशे जनुनासिक सूत्रस्य कः अर्थः नास्ति तव पक्षे अर्थः किमर्थमेतद्वदति इत्युक्ते अच् इति शब्दः अपि न निष्पन्नः तस्य अर्थोपि न निष्पन्नः तर्हि अच् इति शब्दः निष्पादनीयः तस्य अर्थः अयमेव इति निश्चयः कर्तव्यः तदनन्तरमेव उपदेशे जनुनासिक इति सूत्रेण लन् इत्यत्र लकारोत्तर अकारस्य इत्संज्ञा प्राप्नोति तदनन्तरमेव तस्य लोपः प्राप्नोति तदानीमेव लोपः बलवत्तरः इति वक्तुं शक्नोति तावत्पर्यन्तं किमपि वक्तुं न शक्नोति भाष्यकारः तर्हि तस्मिन् सन्दर्भे लन् इत्यत्र अकारस्य किं ग्रहणं स्यात् तस्य हल्त्वं स्यात् हल्त्वे सिद्धे एतत् सर्वम् अनिष्टं स्यात् वाक्यार्थ अभावेन लन् इति अकारस्य इत्संज्ञा लोपयोः अभावेन प्रत्याहारे लोपयोः अभावेन किं भवति तत् पश्यतु हल् प्रत्याहारे लन् इत्यकार प्रवेशे हल् प्रत्याहारे लन् इत्यकार अकार इत्युक्ते किम् अनुनासिक अदाद् एवं वक्तव्यम् तत्र इत्संज्ञाभाववत् इत्संज्ञा अभावः विद्यते इत्संज्ञारहित तत्र लोपप्राप्तिरहित अनुनासिकप्रवेशे सति
लन् इत्यत्र इदानीम् अस्मिन् स्तरे अकारस्य इत्संज्ञा न प्राप्ता, इत्संज्ञा न प्राप्ता इति लोपः अपि न प्राप्तः, परन्तु सः कः तव रीत्या अनुनासिकः। लन् इति अकारप्रवेशे मामागस्त्रायस्व मा इति सः कः अनुनासिकः। किमर्थं मामागस्त्रायस्व इति तद्गृहीतवान् इत्युक्ते तत्र लन् इत्यत्र अकारः अनुनासिकः, एवञ्च अनुनासिकः एव ग्राह्यः इति कश्चन वदेत्, अतः एव तत्सदृशम् अनुनासिकमेव उदाहृतवान्। मा इति सोऽपि अनुनासिकः, लन् इत्यत्र अनुनासिकः, अतः एव तद्गृहीतवान्। पुनः पृच्छति ननु तत्र ह्रस्वः अकारः अयं सः ह्रस्वः तत्र ह्रस्वः अनुनासिकः अकारः, अयं तावत् दीर्घः अनुनासिकः इत्युक्ते तदर्थमेव उक्तवान् प्रत्याहारेषु जातिग्रहणपक्षस्यैव भाष्यकृता सिद्धान्तितत्वेन तेन अकारेण अत्वजातिः स्वीकर्तुं शक्या, एवञ्च अत्वजाति आक्रान्त अनुनासिक अकारः, अनुनासिकव्यक्तिः, अत्वजात्याक्रान्त अनुनासिकव्यक्तिः इत्युक्ते मा इत्यत्र सः ग्रहीतुं शक्यते। एवञ्च मकारस्य अनुस्वारः प्राप्नोति अनुनासिकपक्षे इति, अनुनासिकपक्षे इत्युक्ते मा इति अनुनासिकपक्षः, न तु अनुस्वारपक्षः। अनुस्वारापत्तिः कस्य? मकारस्य अनुस्वारापत्तिः दुर्वारा। सोऽस्ति इत्यादौ अन्यत् किम् एतत् प्रदर्शयति। ननु त्वया जातिपक्षः आदरणीयः इति उक्तं किल? आम्, अतः एव सोऽस्ति इत्यत्र सः अनुनासिकः अपि नास्ति, केवलं तत्रापि भवति इति प्रदर्शयति। एवञ्च प्रथम उदाहरणं तावत् प्रायः तुल्यजातिविशिष्ट इत्युक्ते अनुनासिकत्वविशिष्ट अकारविषये प्रत्युदाहरणं प्रदर्शितम्। इदानीं तावत् अनुनासिकविषयेपि एतत् प्राप्नोति, अनिष्टत्वं प्राप्नोति इति प्रदर्शयति। सुलोपादि आदिशब्देन एवं यद्यद् वक्तुं शक्यते तत्सर्वं स्वीकर्तुं शक्नुमः। अतः एव इत्यस्य वर्णयति प्रत्याहारेण वर्णवर्णिन्यां प्रत्याहारेणुबन्धानाम् इत्यत्र प्रत्याहारपदेन अच् प्रत्याहारस्यैव ग्रहणम्। पश्यतु, प्रत्याहारेणुबन्धानां कथम् अज्ग्रहणेषु इति विद्यते। प्रथमं तावत् प्रत्याहारशब्दः सामान्यशब्दः, अज्ग्रहणेषु इत्यत्र तावत् अच् प्रत्याहारस्य विशेषेण निर्देशः। सर्वस्यापि संशयः भवति। प्रथमं तावत् प्रत्याहारे इति सकलप्रत्याहारान् अपि मनसि निधाय पृच्छति, किञ्चित् दूरं गत्वा तावत् अच् प्रत्याहारविषये पृच्छति, एवञ्च प्रश्नः सकलप्रत्याहारविषयकः एव इति चिन्तयति, तथा नास्ति इति वदति। एवञ्च सः प्रश्नः केवलम् अच् प्रत्याहारविषयकः एव। हल् प्रत्याहारविषयकः इति यदि वदेत् तदानीं तावत् तव तावत् दोषः इत्युक्ते तव यत् न इष्टं तत् त्वया स्व अङ्के आरोप्यते इत्यर्थः। अहं वदामि अच् प्रत्याहारविषये एव, तव तावत् हल् प्रत्याहारविषये यदि वदसि तर्हि अत्यन्तमनिष्टं प्राप्तं। मम पक्षे तावत् सः प्रश्नः अच् प्रत्याहारे एव, तर्हि अच् प्रत्याहारे एव किल तव प्रश्नः, तर्हि हल् प्रत्याहारे नास्ति किल, तर्हि प्रश्नः अपि नास्ति उत्तरमपि नास्ति कुत्र हल् प्रत्याहारविषये। तर्हि इदानीम् अहं किं वदामि, लन् इत्यत्र अकारः तावत् अनुनासिकः भवतु इत्युक्ते यद्यपि प्रश्नः तव नास्ति तथापि तस्य प्रतिफलं तत्रापि भवति। इत्युक्ते अज्विषये यः प्रश्नः कृतः, वस्तुतः सः प्रश्नः अज्विषये कृतः इत्येव अहं वदामि, परन्तु तस्य फलं तावत् हल् विषये न भवति इति नाहं वदामि। तर्हि तत्तुल्यप्रश्नः तवापि भवति, कुत्र अकारस्य किमर्थं ग्रहणं नास्ति इति, तर्हि अकारस्य ग्रहणं भवति, अकारस्य ग्रहणे सिद्धे तस्य हल्त्वं भवति, तर्हि सर्वम्। अतः एव प्रत्याहारेणुबन्धानां कथमद्ग्रहणेषु न इत्यनेन
अर्थकेन अन्ते अर्थकेन इति विद्यते किल अच् प्रत्याहारे शङ्का कृता न हल् प्रत्याहारे प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इत्यनेन एवमर्थकेन तर्हि प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न इति पङ्क्तिः विद्यते किल तस्याः पङ्क्तेः अयमेव अर्थः इति अयमेव विवृणोति अयं यदि न एवं विवृणुयात् तर्हि अस्माभिः अर्थः न ज्ञातुं शक्यते அவர் சொன்னாதான் உண்டு என்னடா அர்த்தம்னா प्रत्याहारे प्रत्याहारशब्देन अस्माभिः कः गृह्यते इत्युक्ते अस्माकं पक्षे प्रत्याहारः नाम अच् अण् इक् इति एते एव किल प्रत्याहाराः अस्माकं पक्षे परन्तु अत्र अस्मिन् भाष्ये अस्मिन् सन्दर्भे यः प्रत्याहारे इति प्रयुक्तः तस्य प्रत्याहारशब्दस्य वर्णसमाम्नायः इत्यर्थः अयुन् ऋलुक् ए ओङ् इति एतत् सर्वं प्रत्याहारः कथं सर अण् अच् इति एते एव किल प्रत्याहाराः एतेषां मूलभूताः एव अयुन् ऋलुक् अण् इति यदि कर्तव्यं तर्हि अयुन् इति सूत्रं स्यात् एवञ्च अयुन् इति वर्णसमाम्नायः तदाधारीकृत्य अस्माभिः निष्पादितः शब्दः अण् इति स एव प्रत्याहारः परन्तु वर्णसमाम्नायः कथं वा प्रत्याहारः इति त्वया निर्दिश्यते पृष्ठे सः वदति प्रत्याहारः अस्य अस्ति इति प्रत्याहारः अस्य वर्णसमाम्नायस्य प्रत्याहारः अस्ति इति कारणात् अयं वर्णसमाम्नायः प्रत्याहारः बोध्यः पश्यतु प्रत्याहारे इस् इक्वल् टु वर्णसमाम्नाये अवगतम् अतः सः वदति कुत्रापि वदति अधः पश्यतु कुत्रापि सः वदति विषमपदविवृतिः एव चिदस्थीमाला तत्र पश्यतु अनन्तरं पश्यतु कुत्रापि एतत् निर्दिष्टं मया दृष्टम् एवञ्च प्रत्याहारे नाम वर्णसमाम्नाये ये एते अक्षु प्रत्याहारे अनुबन्धाः प्रत्याहारे इत्युक्ते वर्णसमाम्नाये ये अनुबन्धाः सन्ति के अनुबन्धाः अयुन् इत्यत्र नकारः लृक् इत्यत्र प्रत्याहारे प्रत्याहार विशिष्ट केनापि प्रकारेण प्रत्याहारविशिष्टाः वर्णसमाम्नायाः प्रत्याहारविशिष्टवर्णसमाम्नायेषु अनुबन्धाः के ते अनुबन्धाः उत्तरत्र तावत् अज्ग्रहणेषु इति अच् प्रत्याहारः निर्दिष्टः प्रत्याहारविशेषः अच् निर्दिष्टः एवञ्च तमेव प्रत्याहारं स्वीकुरु तर्हि अक्षु इत्युक्ते अच् इति प्रत्याहारे अवगतं वा अचि अचोः अक्षु अक्षु प्रत्याहारेऽनुबन्धानां कथम् अज्ग्रहणेषु अज् बोधकसूत्रेषु अक्षु इत्यस्य अज्बोधकसूत्रेषु इत्यर्थः अज्बोधकसूत्राणि कानि इति पृष्टे कानि तानि उपदेशे जनुनासिकयित् इति सूत्रम् अच् इति प्रत्याहारबोधकं सूत्रम् इत्युक्ते तादृशं पदम् इंट्रोड्यूस् करोति इको यनचि अच् इति पदम् इंट्रोड्यूस् करोति एवञ्च तानि सूत्राणि इको यनचि इति सूत्रम् उपदेशे जनुनासिकेत् इति सूत्रम् वृद्धि अन्यत् किमपि अचोरहाभ्यां द्वे इति सूत्रम्
इति एतत् सर्वं सूत्रं किं करोति इति पृष्टे अच् इति पदम् अथवा प्रत्याहारं शब्दं बोधयति अच्बोधकसूत्रेषु अक्षु अच्बोधकसूत्रेषु अथवा इदानीम् अच् इति एकं पदं विद्यते किल तत् पदं कानि सूत्राणि बोधयन्ति इति पृष्टे अयुन् ऋलक् एवोङ् ऐ औच् इत्येतत् सर्वं मिलित्वा एव तत्पदं बोधयन्ति। एवञ्च अक्षु अक्षु इति शब्दः वस्तुतः अक्षु इत्युक्ते वयं किं कुर्मः अच् इति प्रत्याहारः विद्यते किल तस्य बहुवचनमेव अक्षु इति परन्तु एक एव प्रत्याहारः विद्यते किमर्थं तावत् अचि इति वक्तव्य अक्षु इति किमर्थं वदति इति प्रश्नः भवति। अयं वदति व्याख्याति अच् अत्र अच् इत्यनेन अच् बोधकसूत्राणि ग्राह्यानि। अच् बोधकसूत्राणि इत्युक्ते मया प्रथमम् उक्तवत् इको यणचि इति येषु सूत्रेषु अच् इति पदं निर्दिष्टं तत्सूत्रम् अच् बोधकसूत्रम् इति ग्रहीतुं शक्यते। अथवा इति मास्तु किम् अहमपि कथं वदामि इत्युक्ते व्याख्यानं दृष्ट्वा एव अहं वदामि। प्रकृते अच् बोधकसूत्रत्वेन कानि ग्राह्यानि अयून् ऋलक् एवोङ् ऐ औच् एवञ्च तानि सूत्राणि एव अच् बोधकानि। अच् बोधकत्वं कथम् इत्युक्ते एतेषु चतुर्षु सूत्रेषु सत्सु एव अच् इति प्रत्याहारः सिद्ध्यति। अच् इति प्रत्याहारे सिद्धे एव आ इ उ ऋ ल ए ओ ऐ औ इति इष्टानां नवानां वर्णानां ग्रहणं भवति। एतादृशरीत्या एतेषां नवानां वर्णानां ग्रहणार्थं तानि तावत् अपेक्ष्यन्ते इति तानि बोधकसूत्राणि इति गृह्यतां। तत्र व्याख्यां पश्यतु। स्थितिमात्रेण बोधकत्वम् इति स्वीकरोतु। तदानीमेव उपरि पङ्क्तिः गच्छति समन्वयति। तदानीमेव अक्षु अच् बोधकसूत्रेषु प्रत्याहारार्थाः ये एते अनुबन्धाः ययेति इति तत्र अन्वयः ये एते अनुबन्धाः के एते अनुबन्धाः अयून् इत्यत्र नकारः ऋलक् इत्यत्र ककारः एवोङ् इत्यत्र ङकारः इति एते अनुबन्धाः अयौच् इत्यत्र चकारः अपि अनुबन्धाः क्रियन्ते। तेषाम् अनुबन्धानाम् अच् ग्रहणेन अच् इति विद्यते किल अच् ग्रहणं कुत्र विद्यते इको यणचि इत्यत्र अच् ग्रहणं विद्यते। ग्रहणं नाम उच्चारणम्। अचोरहाभ्यां द्वे इत्यत्र अच् ग्रहणं विद्यते। अचः परस्मिन् पूर्वविधौ इत्यत्र अच् इति विद्यते। एवञ्च ते अच् ग्रहणेन तेन अच् ग्रहणेन अच् ग्रहणं कुत्र अस्ति इको यणचि इत्यत्र तत्र विद्यमान अच् ग्रहणेन एतेषाम् इत्युक्ते मध्यगतानाम् अनुबन्धानां नकार ककार तेषां ग्रहणं कस्मात् न इत्यर्थकेन। कस्य अर्थः प्रत्याहारेऽनुबन्धानां कथमद्ग्रहणेषु न। एवमेव तत्र सामान्यतया पठने कथञ्चित् अर्थः अस्माभिरेव कल्प्यते परन्तु सः अर्थः नास्ति इति वदति। प्रत्याहारे इत्युक्ते प्रत्याहारे वर्णसमाम्नाये प्रत्याहारे अनुबन्धानाम् इत्युक्ते प्रत्याहारार्थक अनुबन्धानाम्। अत्र प्रत्याहारशब्देन कः ग्राह्यः अण् इत्यादयः ग्राह्याः। प्रथमं प्रत्याहारशब्देन वर्णसमाम्नायः ग्राह्यः। प्रत्याहारे वर्णसमाम्नाये अनुबन्धानां केषाम् अनुबन्धानाम् अत्र प्रत्याहारार्थाः अनुबन्धाः। अत्र प्रत्याहारशब्देन अण् इत्यादयः। एवञ्च अण् अक् अच् इति एतेषां प्रत्याहाराणाम्
एते प्रत्याहाराः एव अर्थाः केषाम् अनुबन्धानां प्रत्याहारार्थाः ये अनुबन्धाः तेषाम् उनक्काग दान्डा நான் வந்தேன் என்ன விட்டுட்டு போயிட்டேனான்னு கேட்குதான் அது அந்த தாத்பரியம் अयून् इत्यत्र नकारः किमर्थः प्रत्याहारार्थः लक् इत्यत्र ककारः किमर्थः प्रत्याहारः प्रत्याहारार्थः यः नकारः प्रत्याहारार्थः यः ककारः सः ककारः नकारश्च प्रत्याहारेण न गृह्यते त्यज्यते कुत्र अच् इत्यत्र என்னடா உங்களுக்கு ஹெல்ப் பண்ணணும்னு சொல்லிட்டு நான் வந்தேன் நீ என்ன விட்டுட்டு போறியன்ற மாதிரி கேள்வி இது வேற விஷயம் புரிஞ்சுதா अच्युति प्रत्याहार एवं प्रत्याहारार्थाः ये एते अनुबन्धाः कुत्र क्रियन्ते अक्षु क्रियन्ते अक्षु इत्युक्ते अच्युति प्रत्याहारेण अज्बोधकसूत्रेषु ಅದನ್ನ ಅಯೂನ್ ಇತ್ಯಾದಿಷು ಹಂಗೆ ನಾನು ಮಧ್ಯದಲ್ಲಿ ನಕಾರ ಅದರಿಂದ ನಾವು ಪಂಕ್ತಿ ಅನುರೋಧೇನ ವದಾಮಿನ್ ಸೊನ್ನ ನಾನು एवं अच्बोधक सूत्रेषु इत्युक्ते अच् स्थितिं बोधयन्ति सुन्नां अच् अच् प्रत्याहार बोध्य वर्णानां बोधकाः अपदान தெரியும் अच् प्रत्याहार बोध्याः इ उ ऋ इत्येते इति केन ज्ञायते इत्युक्ते अयून् इत्यनेन ज्ञायते एवं च अनया रीत्या ते बोधकाः अक्षु अज्बोधकसूत्रेषु अज्बोधकसूत्राणि एव इदानीं प्रत्याहाराः वर्णसमाम्नायाः तत्र ये ते प्रत्याहारार्थाः अनुबन्धाः क्रियन्ते तेषाम् अज्ग्रहणेन ग्रहणं कस्मान्न प्रत्याहारे अनुबन्धानां कथम् अज्ग्रहणेषु न तत्र अज्ग्रहणेषु इति बहुवचनं किमर्थम् इति प्रश्नः अच्चिति प्रत्याहारः एकः तस्य ग्रहणानि बहूनि सन्ति इको एनचि इत्यत्र अचोरहाभ्यां द्वे अचः परस्मिन् पूर्व सर्वत्र एवं च तेषु एकस्मिन्नपि ग्रहणे तस्य ग्रहणं नास्ति बहूनि ग्रहणानि सन्ति कुत्रापि तस्य ग्रहणं नास्ति कथम् अग्रहणेषु न इति कुत्र प्रत्याहारविषये एव शङ्का कृता अच् प्रत्याहारविषये एव शङ्का मम तावत् त्वं किं त्वया किं क्रियते इत्युक्ते अयं प्रश्नः सकलप्रत्याहारविषयकः इति कृत्वा त्वया अर्थः वर्ण्यते किल तदानीं तव अनिष्टं तव पक्षे एवं च बहु अनिष्टं जातं तव एवं च अत्र पश्यतु एवं च एतद्विषयकः एव प्रश्नः तर्हि मम प्रश्नः नास्ति इति तावत् तूष्णीं स्थातुं न शक्नोषि किं कारणं तवापि अस्य प्रश्नस्य साक्षादयं यद्यपि एतद्विषयकः प्रश्नः एतद्विषयकमेव उत्तरं तथापि एतद्वयम् इत्युक्ते अयं प्रश्नः तवापि भवति मनो तत्र तावत् हेतुत्रयम् उक्तं किल दोषनिवारणाय तत्र एकेन हेतुना अहं तावत् कार्यं साधयामि इत्युक्ते तृतीयहेतुना तव कार्यं तावत् न सिद्ध्यति तृतीयहेतुः तव पक्षे न फलति प्रथमकारणे दोषः अस्ति इति कृत्वा द्वितीयकारणं द्वितीयकारणे दोषः अस्ति कृत्वा तृतीयं कारणं एवञ्च तृतीयकारणमेव नैव सिद्ध्यति तव पक्षे एवञ्च भाष्यकारः सर्वत्र लोपः प्राप्नोति इति यदुक्तं भाष्यकारेण तत्तावत् लकारोत्र अकारविषये न प्राप्नोति इति कृत्वा एवञ्च तावत् अकारस्य हल्त्वम् अवश्यं स्यात् एवञ्च हल् प्रत्याहारे एव एवञ्च प्रसङ्गात् इदमपि वर्णितं वस्तुतः पश्यतु नागेशः सः प्रश्नः हल् विषयेपि भवति इति यदि स्थापयति तदानीमेव तस्य प्रकृते बलम् अयं प्रश्नः सकलप्रत्याहारविषयकः इत्युक्ते हल् प्रत्याहारेपि अयं प्रश्नः भवति तदानीम् इति सम्यक् स्थापयितुं शक्नोति परन्तु नागेशः तथा न करोति यद्यपि अयम् अच् प्रत्याहार तव ओ एवं वा अच् प्रत्याहारे एव अयं विषयः तर्हि हल् प्रत्याहारे मास्ति किल इति तावत् रेण्डु ओरे कल्लिल रेण्डु मांग एकैनेव प्रकरणेन व्याख्यानेन इदं सर्वम् अच् प्रत्याहारविषयकमेव हल् प्रत्याहारविषयकं नास्ति इत्यपि साधयति यद्यपि तथापि हल् प्रत्याहारे दोषः भवति इत्यपि साधयति
भाष्ये च अयुवुन् इत्यादि सूत्रचतुष्टयोपादानेनैव अस्य प्रवृत्तिः दर्शिता तदपि किञ्च अयं प्रश्नः उत्तरं च तत्र अज्विषेकमेव इत्यत्र अन्यत् किं प्रमाणमिति पृष्टे अस्य उदाहरणत्वेन चत्वारि एव सूत्राणि प्रदर्शयति अयुन् ऋलक् एवोङ् ऐ औच् इति तव रीत्या तावत् सर्वं प्रदर्शनीयं तव रीत्या यदि लकारोत्तर अकारः अनुनासिकत्वेन इष्टः तस्य तावत् प्रथमस्तरे तस्य इत्संज्ञा न प्राप्ता लोपः न प्राप्नोति तर्हि तस्य हल् प्रत्याहारेण ग्रहणरूपम् अनिष्टं प्राप्नुयात् तादृश अनिष्टनिवृत्तये चतुर्थं हेतुं सः उक्तवान् स्यात् नोक्तवान् एवञ्च तद्विषये अनिष्टमेव न प्राप्नोति पुरिञ्जदा इನ್ನು ಯೋಚಿಸಿ ಭಾಷ್ये च अयुन् इत्यादि सूत्रचतुष्टयोपादानेनैव अस्य प्रवृत्तिः दर्शिता तत्र प्राधान्यं प्रत्याहारेषु ग्रहणार्थत्वरूपं हलुषु च तथोपदेशस्तेषाम् अक्षु तु स्वराणामेव तथोपदेशः इति प्राधान्यात् तेषामेव संज्ञत्वम् इति भाष्ये स्पष्टम् अन्यदपि संज्ञा इति एकं संज्ञी इति अच् इति संज्ञा अ इ उ ऋ ल ए ओ ऐ औ इति एते संज्ञिनः हल् इति संज्ञा ख य व ऋ ल ङ म न इति एते सर्वेपि संज्ञिनः इदानीं तावत् एकः हेतुः तत्र उक्तः किमर्थं तावत् अनुबन्धानां ग्रहणं नास्ति इति उक्तम् अप्रधानत्वात् इति पश्यतु प्रश्नः कुत्र क्रियते प्रथमविषये प्रश्नः अयुन् ऋलक् एवोङ् ऐ औच् इति वर्णसमाम्नायविषये प्रश्नः क्रियते प्रत्याहारे वर्णसमाम्नाये पश्यतु यदि केवलं वर्णसमाम्नायः दृश्यते विचार्यते तदानीं क्लेशः नास्ति अयुन् अयुन् ऋलक् ऋलक् एवोङ् द्वितीयस्तरः कः इत्युक्ते प्रत्याहारः क्रियते कः अच् इति प्रत्याहारः तृतीयस्तरे अच् इति प्रत्याहारेण सर्वेपि केचन वर्णाः ग्राह्याः के वर्णाः ग्राह्याः इति पृष्टे मध्यगानां स्वस्य च संज्ञा स्यात् इदानीं प्रथमस्तरः तावत् वर्णसमाम्नायः द्वितीयः तावत् प्रत्याहारस्य करणं प्रत्याहारः आदिरन्त्येन अन्त्येन इता सहितः आदिः इति तावत्पर्यन्तं तदानीं तावत् अच् इति प्रत्याहारः कृतः केषां ग्रहणम् इति पृष्टे मध्यगानां सर्वेषां ग्रहणं प्रसक्तम् एवञ्च द्वितीयस्य तृतीयस्य च मध्ये प्रश्नः अच् इत्यनेन के वर्णाः ग्राह्याः मध्यगत्वं तावत् सर्वत्र विद्यते मध्यगत्वं कस्य विद्यते इकारस्यापि मध्यगत्वम् उकारस्यापि मध्यगत्वं नकारस्यापि मध्यगत्वं सर्वस्यापि सर्वत्रापि मध्यगत्वं विद्यते इति कारणात् सर्वेषां ग्रहणं भवति वा इति प्रश्नः तदानीं किं वदति अप्रधानत्वात् ग्रहणं नास्ति अनुबन्धाः इदानीं कः भेदः इत्युक्ते पश्यतु इ उ न ऋ ल ख ए ओ न ऐ औ इति एते सर्वेपि मध्यगाः कः भेदः एतेषाम् अनुबन्धत्वं विद्यते इतरेषाम् अनुबन्धत्वं नास्ति न क इत्यादीनाम् अनुबन्धत्वं मध्यगत्वं सर्वत्र विद्यते अनुबन्धत्वं त्रिषु एव विद्यते प्रश्नः कः अनुबन्धानां ग्रहणं किमर्थं न इति प्रश्नः उत्तरं किं वदति अप्रधानत्वात् इति अस्मिन् सन्दर्भे एते प्रधानाः एते अप्रधानाः इति किम् आधारीकृत्य उच्यते अवगतं वा मध्यगत्वं सर्वत्र विद्यते अननुबन्धाः अपि मध्यगाः अनुबन्धाः अपि मध्यगाः अनुबन्धानां किमर्थं ग्रहणं न इति पृष्टे अप्रधानत्वात् इत्युक्ते तर्हि प्रधानः नाम कः इति प्रश्नः तत्र प्राधान्यं प्रत्याहारेषु ग्रहणार्थत्वरूपं वदति सत्यम् इदानीं त्वया किं वक्तव्यम्
अच् प्रत्याहारेण ये बोध्याः सन्ति ते प्रधानाः, अच् प्रत्याहारेण ये बोध्याः न सन्ति ते अप्रधानाः। एवं किल वक्तव्यं? तदर्थमेव विचारः क्रियते। इदानीं पश्यतु, अच् इत्यनेन के वर्णाः ग्राह्याः तावत् इदानीं न सिद्धं। किं त्वया उक्तं? मध्यगानाम् इति उक्तं। मध्यगत्वं तावत् अनुबन्धेषु अपि अननुबन्धेषु अपि विद्यते। तर्हि द्वयोः ग्रहणं भवति वा इति पृष्टे अप्रधानत्वात् एतेषां ग्रहणं नास्ति। किं नाम प्राधान्यम् इति इदानीं न उक्तं। त्वया किं वक्तुं शक्यते? प्रत्याहारेण ये वर्णाः बोध्याः ते प्रधानाः इत्युक्ते के बोध्याः इति तदर्थमेव विचारः। एते बोध्याः इति यदि त्वया पूर्वमेव ज्ञातं तर्हि विचारः एव न संगच्छते किल। तर्हि किं नाम प्रधानत्वम् इति पृष्टे वदति। सत्यम्, अस्मिन् स्तरे तावत् निश्चेतुं न शक्नुमः, परन्तु ग्रहणम् उद्दिश्य अथवा ग्रहणमेव उद्दिश्य अथवा ग्रहणं विना अन्यत् किमपि अनुद्दिश्य यत् उपदिष्टं तत्सर्वं प्रधानम् इत्युक्ते। इदानीं पश्यतु, अयुन् इत्यत्र नकारः अपि मध्यगः, इ उ इति एतेपि मध्यगाः। नकारस्य अन्ते उपदिष्टः नकारः। हलन्त्यमिति सूत्रेण तत् इत्संज्ञा क्रियते। किमर्थम् इत्संज्ञा क्रियते इति प्रश्ने आदिरन्तेन सहेता इत्यनेन प्रत्याहारकरणार्थं। तर्हि नकारस्य प्रत्याहारः इति एकं फलं विद्यते। ऋलक् इत्यत्र ककारस्य प्रत्याहारार्थत्वं विद्यते। अवगतं वा? एवोङ् इत्यत्र नकारस्यापि प्रत्याहारार्थत्वं विद्यते। इ उ ऋ लृ ए उ इत्येतेषां तादृशफलं नास्ति। एवञ्च ग्रहणरूपं फलं विना अन्यत् फलं येषां नास्ति ते तावत् ग्रहणार्थाः। अवगतं वा? एवञ्च ग्रहणार्थत्वं येषु विद्यते इत्यस्य ग्रहणभिन्नार्थत्वं येषु नास्ति ते प्रधानाः। नकारेषु तावत् ग्रहणभिन्नार्थत्वं विद्यते। ग्रहणं कर्तव्यं वा न वा इति तावत् तत् विमतं विद्यते, परन्तु प्रत्याहारार्थत्वं तावत् निश्चितं विद्यते, तत् न विमतम्। अवगतं वा? एवञ्च येषु ग्रहणार्थत्वं विद्यते ते प्रधानाः। एतेषु ग्रहणार्थत्वं न, ग्रहणार्थत्वशब्दस्य ग्रहणभिन्न अनर्थकत्वम् इत्यर्थः। परन्तु नकारादीनां ग्रहणभिन्न प्रत्याहाररूपफलवत्वम् अस्ति। एवञ्च तेषाम् अप्रधानत्वं विद्यते। प्रधानाः नाम के इति पृष्टे ग्रहणार्थकाः प्रधानाः। ग्रहणार्थकाः इति शब्दस्य ग्रहणभिन्नार्थशून्याः। ग्रहणभिन्नार्थशून्याः इ उ इत्यादयः ग्रहणभिन्नार्थसहिताः एव नकारादयः, अतः ते अप्रधानाः इत्येवं व्याख्याने कृते अप्रधानत्वात् तेषां ग्रहणं न इति सिद्ध्यति। कुर्यात् समर्थनं पण्णारु। तत्र प्राधान्यं प्रत्याहारेषु ग्रहणार्थत्वरूपं प्रत्याहारेषु इत्युक्ते अच् इति प्रत्याहारे ग्रहणमेव इ उ इत्यनयोः फलम्। अच् इति प्रत्याहारे ग्रहणमेव नकारस्य फलम् इति वक्तुं न शक्नुमः। तस्य तद् भिन्नमपि फलं विद्यते। எதுக்குடா வந்தார்? இல்லை சார் உங்களை பார்க்க தான் சார் வந்தோம். பொய்ய, இவன் ஏதோ மெட்ராஸ்க்கு வந்து ஏதோ பாரிஸில் பர்ச்சேஸ் பண்ண வந்தான். இவன் பர்ச்சேஸ் பண்ண வந்துட்டு உங்களை பார்க்க போய் தானே அது. நான் உடனே கேட்குறேன், ஏன்டா பாரிஸுக்கு தாண்டா வந்தேன்னு. பாரிஸுக்கு வந்தேன், இருந்தாலும் உங்களை பார்க்க வந்தேன் சார். இது என்னை பார்த்து வந்தேன்னு சொல்லக்கூடாது. அப்போ என்னை பார்க்க வந்தேன்ற சப்தம் என்ன அர்த்தம்னா, என்னை பார்க்க மட்டும் வந்தால் தான் என்னை பார்க்க வந்தேன்னு சொல்ல முடியும். என்னையும் பார்க்க வந்தேன், இன்னையும் பண்ண வந்ததுன்னா அப்போ வந்து என்னை பார்க்க வந்தேன்னு சொல்லக்கூடாது. சொல்கிறோமா இல்லையா? அதே தான் கிரகணார்த்த சப்தத்துக்கு அர்த்தம். புரிஞ்சுதா? கிரகணார்த்தம்னா கிரகண பின்ன அர்த்த சூன்யத்துவம்னு அர்த்தம். அர்த்தாகடிதத்துவம்னு சொல்லணும்.
प्रत्याहारेषु ग्रहणार्थत्वं हलुषु च तथोपदेशः तेषां हलुषु हलुषु न हा या वारा இதுக்கு எப்படின்னா तथोपदेशः हकारोत्तर अकारम என்னன்னார் मध्यगत्वं विद्यते இன்னும் சூப்பராக சொல்கிறார் பாரு இவர் हकारोत्तर अकारस्यापि मध्यगत्वं विद्यते यकारस्यापि मध्यगत्वम् अकारस्यापि मध्यगत्वं लन् इत्यत्र अकारस्यापि मध्यगत्वं तथापि तेषां न केवलं ग्रहणार्थत्वं ग्रहणभिन्नार्थत्वं உன் பக்கம் எடுத்துக்கோ உனக்கு நான் உனக்கு அனுகூலமாக சொல்லிக் கொடுப்பேன் என்னன்னார் लन् इत्यत्र अकारोत्तर लकारोत्तर अकारः किमर्थः सः इत्युक्ते सः तावत् अनुनासिकः किमर्थं सः तस्य किम् किम् इत्संज्ञा भवति अनुबन्धत्वं किमर्थम् अनुबन्धत्वम् इत्युक्ते यदि प्रत्याहारार्थं भवति एवञ्च तत्र प्रत्याहारबोध्यत्वम् अदान सोल्ल ग्रहणार्थत्वं मट्टुम इल्ल प्रत्याहारेषु ग्रहणार्थत्वं मट्टुम इल्ल प्रत्याहार करणार्थम अदु प्रत्याहार ग्रहणं वेरे प्रत्याहार घटकं वेरे प्रत्याहार घटकंना प्रत्याहार स्वरूपं सिद्धिकर्ति इदर कारणमायिट्टोम प्रत्याहार ग्रहणंना प्रत्याहार बोध्यं अर्थं प्रत्याहारेषु ग्रहणार्थकत्वं पुरिंजा प्रत्याहारेषु ग्रहणम् अर्थः येषां ते ग्रहणार्थाः प्रत्याहार बोध्याः इत्यर्थः प्रत्याहार बोध्यत्वमेव तेषां फलम् इत्युक्ते प्रत्याहार बोध्य भिन्नरूप फलं नास्ति इत्यर्थः அந்த நிச்சயமானாலே நீ எதுக்குடா வந்திருக்க வேற எதுக்கும் வரலையா நீ தான் நான் நல்ல பையனை பார்க்க வந்தேன்னு சொல்லணும் புரிஞ்சுதா அதுக்காக हलुषु च तथोपदेशस्तेषाम् अक्षु तु स्वराणामेव तथोपदेशः तथोपदेशः इत्युक्ते कः प्रत्याहारेषु ग्रहणार्थत्वं विद्यते किल तत् कुत्र विद्यते अक्षु अक्षु इत्यत्र आ ई आ अकारं त्यजतु ई उ ण ऋ ल क इति एतेषां मध्यगत्वं तथापि तेषां स्वराणामेव प्रत्याहारेषु ग्रहणार्थत्वम् इत्युक्ते प्रत्याहारेषु ग्रहणार्थत्वं विना तद्भिन्नार्थकत्वम् इकारादिषु नास्ति हल्षु च तथोपदेशस्तेषाम् अक्षु तु स्वराणामेव तथा उपदेशः इति प्राधान्यात् तेषामेव संज्ञत्वं तेषाम् इत्युक्ते ई उ इत्यनयोः एव संज्ञत्वं नकारस्य संज्ञत्वं नास्ति संज्ञत्वम् इत्युक्ते अच् प्रत्याहार बोध्यत्वं ऋल इत्यनयोः एव संज्ञत्वं ककारस्य बोध्यत्वं नास्ति इत्येवं रीत्या अवगतं वा इति भाष्ये स्पष्टम् हल्षु च तथोपदेशस्तेषाम् इत्यत्र किञ्चित् वक्तव्यम् उपरि पश्यतु न च हसादि प्रत्याहारे टग्रहणस्यापत्तिरिति वाच्यं हकारादिषु पुनः पुनः अकारोच्चारणेन उच्चारणार्थवर्णरहितहलां तद्घटितप्रत्याहारे ग्रहणाभावस्य वक्तुं शक्यत्वात् अन्यद्वदति अनन्तरं पाठयामि श्रीगुरुभ्यो नमः।